గతంలోని గాయాల తాలూకు అక్కసులు లేని స్థితి కోసం ప్రార్థించండి. ॐ सच्चिदानन्द परब्रह्मा पुरुषोत्तम परमात्मा श्री परञ्ज्योति भगवती समेत श्री परञ्ज्योति भगवते नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्काशम् हारनूपुरशोभितम् रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुम्। कुटिलालकसंयुक्त पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरम् कृष्णं वन्दे जगद्गुरुम्। मन्दारगन्धसंयुक्तम् चारुहासं चतुर्भुजम् बर्हिपिञ्चावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्राक्षम् सुकृतस्य लोकेता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपतिं पाहि मां यज्ञनियम्। एता असदन्नसदन्नेता एता असदन् सुकृतस्य सुकृतस्यासदन्नेता एता असदन् सुकृतस्य असदन् सुकृतस्य सुकृतस्यासदन्नसदन् सुकृतस्य लोके लोके सुकृतस्यासदन्नसदन् सुकृतस्य लोके सुकृतस्य लोके लोके सुकृतस्य सुकृतस्य लोकेतास्ता लोके सुकृतस्य सुकृतस्य लोकेता सुकृतस्येति सुकृतस्य लोकेतास्ता लोके लोकेता विष्णो विष्णोता लोके लोकेता विष्णो ता विष्णो विष्णोतास्ता विष्णो पाहि पाहि विष्णोतास्ता विष्णो पाहि विष्णो पाहि पाहि विष्णो विष्णो।